राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 64 गोविंद अभिषेक। ट्यून मोक्षाब्दी। लास्ट श्लोक सांद्र। आलोक्य शैलो धरणातिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमद्य विश्वे नन्दं भवज्जातकमन्वभृच्छन् गर्गोतितो निर्गतितो निजाय वर्गाय दातेन तव प्रभावः पूर्वाधिकस्त्वयि अनुराग येषाम् ऐतिष्ठ तावद् बहुमानभारः ततो वमानोदित तत्त्वबोधः सुरादिराज सह दिव्यगव्याम् उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्गितमभ्यसिञ्चत् ऐरावतोपाहृत दिव्यगङ्गा पादोऽपिरिन्द्रोऽपि च जातहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तदाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रभेते भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमकाः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससम्भ्रमं तेन जलातिपेन प्रभूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तक्षणमात्मगेहं पिता वदत्तचरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनपत्तदृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुराभमन्यैस्त्वमदीदृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्नाः खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते करपदरवदेवं देवपुत्रावतारे निजपदमणवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामयेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।